ओम श्री गुरुभ्यो नमः श्री महागणाधिपतये नमः हरिः ओम। इप्पुडु मनं मरकत श्रीचक्रं मीद हरिद्रोदक अभिषेकं चेसुकुंटां। ओम गणानांत्वा गणपतिकुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसाधनम्। श्री गुरुभ्यो नमः श्री महागणाधिपतये नमः हरिः ओम। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं बिन्दे यंगामस्वं पुरुषानहं अश्वपूर्वां रथमध्यां अस्तिनाद प्रबोधिनीं प्रियं देवीं पह्वजे श्रीर्मा देवी जुषतां कांसोऽस्पितां हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो पह्वजे श्रियं चंद्रां प्रभासां यथा ज्वलन्तीं प्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्व तस्य फलानि तपसानि दन्तुमाजान्तराजाश्च बाह्या अलक्ष्मी उपैतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे क्षित्पिपाशामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वार्निर्नतमे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीकुं सर्वभूतानां तामिहोपह्वजे स्त्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनागुं रूपमन्नस्य मयि स्त्रीस्त्रियतां यशः कर्दमेन प्रजा भूता मयि शम्भवकर्दमा स्त्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु निग्धानि चिक्लीतव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् महावह जातवेदो लक्ष्मीमनपगामिनीम्। यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्वानु विन्देयम् पुरुषानहम्।